नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः 22तमः श्लोकः अहमत्र पठामि। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। अथ श्लोकस्य पदच्छेदः। ये हि संस्पर्शजाः भोगाः दुःखयोनयः एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। अनन्तरम् अन्वयः। संस्पर्शजाः भोगाः ये ते दुःखयोनयः एव हि ते आद्यन्तवन्तः कौन्तेय बुधः तेषु न रमते। अन्ते श्लोकस्य सारांशश्च। विषयसम्पर्कात् उद्भूयमानाः ये सुखानुभवाः ते दुःखहेतुकाः भवन्ति, यतः तेषाम् आदिः अन्तश्च भवन्ति। भो अर्जुन, ज्ञानी तेषु न रमते इति श्लोकस्य सारांशः। धन्यवादः।